शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमो नमः ओम गणानन्त्वा गणपति गवामहे प्रियानन्त्वा प्रियपति गवामहे निधीनान्त्वा निधिपति गवामहे वसोममयाहमजानि गर्भदमा स्वपदाति गर्भदम्माम्बे अम्बिकें बालिके नमानेति गजुना ससदुष्पगाः सुत्रिकान्तां वीरवासनिम्म गायत्री दुष्टुप जगतनुरूपं ध्यातः प्रतुष्णयाककुब्जोजीभिः शम्यन्दुत्वा द्विपदाजा चतुष्पदा त्रिपदाजा षड्पदाः विचन्दाजा छन्दाः शुचिभिः शम्यन्दुत्वा सहस्तोमाः सहचन्दस्याव्रतः सह प्रमारिजयः सप्तदेव्याः पूर्वे काम्बन्धामनुतधीरान् वाले विरेरत्यो नरस्मिन्नां जाग्रतो दूरमुदेति देवन्दतु सुप्तसतदैवेति दूरङ्गमञ्ज्योति काञ्ज्योतिरेकन्दनमे मनः शिवसङ्कल्पमस्तु जैन कर्माण्यपसो मनैकिणो यज्ञैकरणमन्ति विदते कुतीराः तदपूर्वं यक्षमन्तः प्रजानन्दनमे मनः शिवसङ्कल्पमस्तु चित्प्रज्ञानमृतजेतो दृष्टज्योतिरन्तरं प्रजासो स्मान्नरिते किञ्चन क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जैनेदाम्भूतं भवनं भविष्यत् परिगृहीतमृतेन सर्वं माजेन जिज्ञस्ता यते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु जैनेदाम्भूतं भवनं भविष्यत् परिगृहीतेन जैन जिज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु स्मिसितगुं सर्वमोदं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुकारतिर्स्वानि विजनमनुक्या नेनीयते वेसुर्वाजिने वरत्प्रतिष्ठन् जतिजयन् जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओम ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादो सभूमिकुं सर्वसर्ववादितसदाङ्गुलं पुरुषे वेदकुं सर्वं यद्भूतं यजवाव्यं उदामृतद्वदे दानो जदन्नेनातिरोहति तावानस्य महिमादो जायात् पूरुषः पादोऽस विद्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्भवते पुरुषः पादोऽसि यावत् पुनः ततोऽपि ॐ रामसाधनानसने अपि ततो विराट जायत विराजो वदि पूरुषः सजातोतिर्जदवजात् भूमिमतो पुरः तस्मादन्या सर्वदा सम्प्रतं मृगराज्यम् अजोताचक्रे वायुव्यानारण्या ग्राम्या चि तस्मादज्ञा सर्वोत्तरिजः दामानयगिरे छन्दाघुषयगिरि तस्मादजायत तस्मादस्व अजायन्त जेकेचो भयादतः काल्भो अजगिरे तस्मादस्माजात अजावयः तञ्जग्नं परिग्रोक्षन्मुरुगन्धासंकृतः तेन देवाय जन्तधार्यारिके चि तत्पुरुषं यदतो गतिधाव्यकल्पयिता मुखं किमस्यासीत् किं बाहो किमोरूपादाहु चेत् ब्राह्मणो मुखमासीद्बाहो राजन्यः कृतः गुरु तदसजद्वैश्यः पदव्यागुं शूद्रो अजायतो चन्द्रमा मनसो जातसख्योः सूर्यो अजायतो श्रोत्राद्वायुज प्राणसुमुखः अग्निरजायतो नाभ्यवासीदन्तरिक्षो श्रीष्णोर्देवो समवर्ततो पदव्यामुवर्तिता श्रोत्रात्रधातूकान् अकल्पयन्नाजत्पुरुषेण अभिकादेवो चन्द्रमतो वसन्तो स्यासीदाज्यं क्रेग्मिद्मः शरद्वभिः सप्तास्यासन् परितः श्री सप्तसमिदः पिताहारेवाजतञ्जन्तनपान अवन्नन् पुरुषां वसुं माजनेन जग्नमय जन्तदेवास्तानि धर्माणि प्रथमान्यासन्नादे